ओम सर्वांतर जामिने देव बीज भयंतः आत्म अस्थाय परं शुद्धं आसनं कल्प्याम्यहम् इदं आसनं स्वलक्ष्मिक दामोदराय नमः। जल लऽ लिअ अर्घामे। जल अर्घामे ओम यस्य दर्शन दीक्षन्ति देवा स्वाधिष्ठ सिद्धये तस्मै ते परमेश्वराय स्वागतं स्वागतं च मे ओम पितार्थे अनुगृहं तस्मिन् सफलं जीवात्मने मे आगतो देव देवेश सुस्वागतम इदं वपो इदं स्वागतम ओम स्वलक्ष्मित दामोदराय नमः। फिर जल लिअ। ओम जद भक्ति लेश संपर्कात् परमानंद संभव तस्मै ते चरणाब्ज पाद्यं शुद्धाय कल्पये इदं पाद्यं स्वलक्ष्मिक दामोदराय नमः। फिर जल लिअ। ओम तापत्रय हरं दिव्यं परमानंद लक्षणं अथर्थ तस्य दाता त्वं तवार्घं तवा अर्घं।